भूषणं दानं सत्यं कंठस्य भूषणं श्रोतस्य भूषणं शास्त्रं भूषणे किं प्रयोजनम् गुरु यत्र परिवादो निंदा वापि प्रवर्तते कर्णौ तत्र विघातव्यो गंतव्यो वा ततोऽन्यतः ॐ त्र्यम्बकं यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकमिव बंधना मृत्योन्मुक्षीयमामृता कस्यचित् मित्रं न कस्यचित् रिपुः व्यवहारिणीव जायन्ते मित्राणि दृष्टिपूतं नसीत् पादं वस्त्रपूतं जलं पिबेत् सत्यपूतां वदेत् वाचं मनः पूतं समाचरे शांति शांति।